श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः। साभास बुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः। आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा। ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम्। न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि। इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ। मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः। साभास बुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः। आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा। ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम्। न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि। इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ। मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः। साभास बुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या
जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदयस्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदयस्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि
इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः। साभास बुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः। आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा। ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम्। न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि। इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः। साभास बुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः। आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा। ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम्। न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि। इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं
मेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणुयत्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदय स्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणुयत्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभासबुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च
नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्। श्रीराम हृदयस्तोत्रम्। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु यत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम् आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान् जलाशये महाकाशस्तद्वच्छन्न एव हि प्रतिबिम्बाख्यं परं दृश्यते त्रिविधं नभः बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः साभास बुद्धेः कर्तृत्वमविच्छिन्ने विकारिणी साक्षिण्यारोप्य ये भ्रान्त्या जीवत्वं च तथा बुधैः आभासस्तु मृषा बुद्धिर्विद्याकार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा ऐक्यज्ञानं यदुत्पन्नं महावाक्येन चात्मनोः तदा विद्यास्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम् न ज्ञानं न च मोक्षः स्यात् तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमेन्द्रादपि राज्यतोऽधिकम्।